वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे अद्य अस्ति 39तमं सत्रम्। पूर्वतने सत्रे वयं षष्ठस्य अध्यायस्य परिशीलनम् आरब्धवन्तः स्मः। तस्य एव परिशीलनम् अनुवर्तयामः इदानीं। 44,100तमं पृष्ठं पश्यामः। अग्रिमं वाक्यम् अत्र अस्ति। मन्दहासपूर्वकम् आशीर्वदति गुरुः। शिष्यः गुरोः दर्शनार्थं गच्छति, नमस्कारं करोति। तदा गुरुः मन्दहासं प्रकटयति। तेन सह आशीर्वादमपि करोति। तस्मिन् अवसरे तद्विवरणार्थम् एतद् वाक्यं प्रयुज्यते। मन्दहासपूर्वकम् आशीर्वदति गुरुः। अत्र आशीर्वदति इति क्रियापदं प्रयुक्तम् अस्ति, किन्तु आशीर्वदति इति तिङन्तरूपं नास्ति। किं वक्तव्यं तर्हि इति चेत् आशिषं वदति इति प्रयोगः एव साधुः। अतः किं वक्तव्यं? मन्दहासपूर्वकम् आशिषं वदति गुरुः। एवं वाक्यप्रयोगः करणीयः। आशीर्वादशब्दं श्रुत्वा भ्रान्त्या केचन आशीर्वदति इति रूपं प्रयुञ्जते। आशीर्वादशब्दः अस्त्येव। गुरुः आशीर्वादं करोति तथा प्रयोक्तुं शक्यते एव। आशिषः वादः आशीर्वादः, आशीर्वादशब्दः अस्त्येव। तं शब्दं श्रुत्वा तेन संस्कारेण आशीर्वदति इति प्रयोगः कृतः स्यात्, किन्तु सः प्रयोगः असाधुः। आशीर्वादः इत्यत्र तु आशिषः वादः इति षष्ठी तत्पुरुष समासः। तत्र आशीर्वादयोः योगं दृष्ट्वा कैश्चित् भ्रान्त्या लटि अपि तयोः योगः क्रियते। आशीष शब्दस्य वाद शब्दस्य च योगं तत्र दृष्ट्वा लट्लकारेपि तथैव योगः कृतः अस्ति। न हि आशीष शब्दः गतिसंज्ञा शब्दस्य गतिसंज्ञा अस्ति, येन च सः क्रियापदेन सह पूर्वप्रयोगं प्राप्नुयात्। केषाञ्चित् शब्दानां गतिः इत्येका संज्ञा अस्ति। यदि गतिसंज्ञा अस्ति तर्हि समासे पूर्वपदत्वेन तस्य प्रयोगः,
अनन्तरं क्रियापदस्य प्रयोगः अपि भवितुमर्हति, किन्तु तस्य आशीष शब्दस्य गतिसंज्ञा नास्ति। येन च सः क्रियापदेन सह पूर्वप्रयोगं प्राप्नुयात्। आशीष शब्दस्य तु कर्मत्वमेव। आशीष शब्दः सकारान्तः स्त्रीलिङ्गः। आशीः, आशिषौ, आशिषः, आशिषम्, आशिषौ, पुनः आशिषः इत्येव रूपाणि भवन्ति। अतः निर्णयः एषः, आशीर्वदति इति कदापि न वक्तव्यम्। आशीर्वादं करोति इति वक्तुं शक्नुमः, अथवा आशिषं वदति इति वा प्रयोक्तुं शक्नुमः। अग्रिमं वाक्यं, यदि आतङ्कवादविषये प्रतीकारः न चिन्त्यते तर्हि जनाः प्रतिदिनं मरिष्यन्ति। अत्र क्रियापदं प्रयुक्तमस्ति मरिष्यन्ति इति। मरिष्यन्ति इति साधु एव। साधु न स्यात् इति किमर्थं संशयः भवति इति चेत्, मरणं प्राप्नोति इत्यर्थे एकमेव क्रियापदं प्रयुञ्ज्महे चेत् म्रियते इति वक्तव्यम्। म्रियते इति तु आत्मनेपदी रूपमेव अस्ति। लट्लकारे म्रियते इति उच्यते, तर्हि लृट्लकारेपि तथैव मरिष्यते इति वक्तव्यं भवेत् खलु। एवं संशयः भवितुमर्हति। अतः उच्यते मरिष्यन्ति इति साधु एव। किमर्थम् इति चेत्, प्राणत्यागार्थकः मृङ् धातुः, मृङ् प्राणत्यागे इति धातुः, सः आत्मनेपदी एव। किन्तु म्रियतेः लुङ् लिङ्गोश्च इति सूत्रेण लुङ् लिङ्गोः शिति च आत्मनेपदित्वं विहितम् अस्ति। सर्वत्र न, अत्र केवलम् आत्मनेपदित्वं विहितम् अस्ति। मरिष्यति इत्यत्र स्यप् प्रत्ययः, मरिष्यति मृङ् धातुः अनन्तरं स्यप् प्रत्ययः अस्ति, अनन्तरं तिङ् अस्त्येव। अत्र यः स्य प्रत्ययः अस्ति सः न षित्, शकारः तत्र इत् अस्ति चेत् षित् भवति। स्य इति प्रत्ययः न षित् अस्ति, अतः तस्य न आत्मनेपदित्वं प्राप्तम्, परस्मैपदित्वमेव प्राप्तं भवति। अतः मरिष्यति इति रूपम्। एवं च आत्मनेपदिनः अपि मृङ् धातोः भविष्यद्रूपं परस्मैपदिनः इव भवति। तिबादयः भवन्ति न तो तङादयः। प्रत्ययान् वयं जानीमः एव। तिप् तस् झि, सिप् तस् था, मिप् वस् मस् इति परस्मैपदी प्रत्ययाः। एवमेव ता आतां झा, थास् आथां ध्वम्, इड् वहि महिङ् इति आत्मनेपद प्रत्ययः। अतः एव अत्र परस्मैपद प्रत्ययाः भवन्ति, तदर्थं परस्मैपदी भवति एषः धातुः लृट्लकारे। ते एव प्रत्ययाः भवन्ति। अतः मरिष्यति इति कथने कोऽपि दोषः नास्ति। अतः कश्चन जनः अद्य म्रियते, श्वः अथवा भविष्यत्काले सः
मरिष्यति इति वक्तव्यम्। सुप्रसिद्धः संस्कृतकविः अस्ति महोदयस्य अभिराजराजेन्द्रमिश्रः। तस्य प्रसिद्धम् एकं पद्यमस्ति। संस्कृतभाषा कीदृशी इति चेत् नमृता म्रियते मरिष्यति वा, एषा भाषा। नमृता म्रियते मरिष्यति वा, एकत्रैव म्रियते मरिष्यति द्वयोरपि प्रयोगः कृतः अस्ति। साधु। अग्रिमं वाक्यमस्ति। आपणिकः वस्तूनि विक्रीणाति। आपणिकः वस्तूनि विक्रीणाति। विक्रीणाति इति अपशब्दः। विक्रीणीते इति आत्मनेपदिरूपं प्रयोक्तव्यम्। आपणिकः वस्तूनि विक्रीणीते। यद्यपि क्रीञ् धातुः क्रीञ् द्रव्यविनिमये इत्येषः धातुः उभयपदी अस्ति। क्रीणाति क्रीणीते इति रूपद्वयमपि संभवति। तथापि वि इत्यस्य उपसर्गस्य योगे तु नित्यम् आत्मनेपदी। वि क्रीणाति, अत्र वि इति उपसर्गस्य योगः अस्ति। तदा तु नित्यम् आत्मनेपदे विक्रीणीते। सूत्रमस्ति परिव्यवेभ्यः क्रियः इति सूत्रेण आत्मनेपदित्वं विहितम् अस्ति। तच्च आत्मनेपदित्वं नित्यं विकल्पेन नास्ति। अतः विक्रीणीते इत्येव रूपम्। व्यवाद्युपसर्गरहितः तु क्रीन् उभयपदी। अतः क्रीणाति क्रीणीते इति रूपद्वयमपि साधु। कश्चन ग्राहकः आपणं गत्वा लेखनीं क्रीणाति अथवा सः लेखनीं क्रीणीते। किन्तु आपणिकः यः अस्ति सः लेखनीं विक्रीणीते एव। तत्र तु विक्रीणाति इति न वक्तव्यमेव। सरलः उपायः विक्रयणं करोति इति कथनमेव अस्ति। अन्यथा विक्रीणाति इति न वक्तव्यं, विक्रीणीते इत्येव वक्तव्यम्। अग्रिमं वाक्यमस्ति। श्रमः एव जयते इति प्रसिद्धं वाक्यं। येषु दिनेषु व्यवहारम् आगतम् एतद् वाक्यमस्ति। श्रमः एव जयते इति। जयते इति अपशब्दः। जयति इति प्रयोक्तव्यम्। श्रमः एव जयति इति प्रयोगः करणीयः। जयार्थकः जि धातुः परस्मैपदी एव। जि जये धातुः परस्मैपदी एव। अतः जयति इत्येव शुद्धम्। तर्हि प्रश्नः भवितुमर्हति। प्रसिद्धं वाक्यमस्ति सत्यमेव जयते इति पृच्छन्ति चेत् सत्यमेव जयते इत्यत्र जी धातोः आत्मनेपदित्वं दृष्ट्वा अत्रापि जयते इति प्रयोगः कृतः। तत्र तु अस्ति, किन्तु सत्यमेव जयते इति तु छान्दसं वाक्यं। छन्दसि भवं छान्दसं वाक्यं
वैदिकः प्रयोगः सः अस्ति। श्रमः एव जयते इति तु येषु दिनेषु प्रयुक्तं लौकिकं वाक्यम् अस्ति। लोके तु जयतिः परस्मैपदी एव। विपराभ्यां योगे तस्य आत्मनेपदित्वं विहितम् इति तु अन्यदेतत्। नाम वि इति उपसर्गः अस्ति चेत्, तथैव परा इति उपसर्गः अस्ति चेत् लौकिकस्यापि तस्य आत्मनेपदित्वमेव। तदा तु विजयते पराजयते इति रूपं भवति एव, किन्तु जयते इति तु भवितुमेव नार्हति। सत्यमेव जयते इत्यत्र तु अस्ति, किन्तु सः प्रयोगः छान्दसः प्रयोगः अस्ति। तं प्रयोगम् अनुसृत्य वयमपि तथैव प्रयोक्तुं न शक्नुमः। अस्माभिस्तु जयति इत्येव प्रयोगः करणीयः। श्रमिकः जयति, सैनिकः जयति, किमपि उच्यतां, किन्तु जयति इत्येव वक्तव्यम्। सत्यमेव जयते तस्य तु उच्चारणं तथैव करणीयम् अस्माभिः। अग्रिमं वाक्यं, वयं श्वः प्रस्थास्यामः। अतिथयः गृहम् आगताः सन्ति, द्वित्राणि दिनानि अतीतानि सन्ति, रात्रौ वार्तालापं कुर्वन्तः सन्ति। ते वदन्ति वयं श्वः प्रातःकाले प्रस्थास्यामः। प्रस्थास्यामः इति अपशब्दः। प्रस्थास्यामहे इति प्रयोक्तव्यम्। गतिनिवृत्त्यर्थकः स्था धातुः, ष्ठा गतिनिवृत्तौ इति धातुः केवलः परस्मैपदी। सः धातुः केवलः अस्ति चेत्, इत्युक्ते उपसर्गादिरहितः भवति चेत् सः धातुः परस्मैपदी भवति। लट्लकारे तिष्ठति इति रूपम्। सः एव सम् अव प्र वि इत्येतैः उपसर्गैः युक्तः भवति चेत् आत्मनेपदित्वं प्राप्नोति। तदा तु समवप्रविभ्यः स्थः इति सूत्रम्। तदा तु सम् इति उपसर्गः अस्ति चेत् सन्तिष्ठते। तिष्ठति सन्तिष्ठते, तिष्ठति अवतिष्ठते, तिष्ठति प्र उपसर्गः अस्ति चेत् प्रतिष्ठते, एवमेव वितिष्ठते इति रूपाणि भवन्ति। अतः प्रतिष्ठते इति लट्लकारे रूपम्, तस्य एव लिट्लकारे प्रस्थास्यते इति रूपं भवति। उत्तमपुरुषे बहुवचने वयं प्रस्थास्यामहे इति वक्तव्यम्। अतः उचितः प्रयोगः भवति वयं श्वः प्रस्थास्यामहे इत्येव। अग्रिमं पृष्ठं प्रथमं वाक्यमस्ति, मया न कदापि असत्यपक्षः आश्रियते। अहं सर्वदापि सत्यस्य पक्षमेव आश्रयामि। मया सत्यस्य पक्षः एव आश्रियते। असत्यस्य पक्षः कदापि न आश्रियते इति कश्चन वदति। आश्रियते इति अशुद्धम्। आश्रियते, श्री इत्यत्र इकारस्य ह्रस्वरूपेण प्रयोगः अशुद्धः। आश्रीयते इति प्रयोक्तव्यम्।
सेवार्थकस्य श्रिञ् धातोः श्रिञ् सेवायाम् इति धातुः तस्य धातोः कर्मणि यकि अकृत् सार्वधातुकयोः दीर्घः इति सूत्रेण दीर्घः विधीयते अतः आश्रीयते इति रूपं भवति मया सत्यस्य पक्षः एव आश्रीयते असत्यस्य पक्षः न आश्रीयते एवं दीर्घसहितं रूपमेव प्रयोक्तव्यम् अस्माभिः अग्रिमं वाक्यम् अस्ति अहो अत्र मशकाः दंशन्ति माम् मशकाः मां दंशन्ति अत्र प्रश्नः कः इति चेत् दंशति इति वक्तव्यम् उत दशति इति वक्तव्यम् इति प्रश्नः अत्र ग्रन्थकारः अग्रे लिखति दंशति दशति इति उभयता अपि प्रयोगः शक्यः अतः मशकाः दंशन्तु नाम दशन्तु नाम दंशति इति वा उच्यतां दशति इति वा उच्यतां मशकः कथम् उभयोः साधुत्वं कथम् इति चेत् दंशदशने इति प्रथमगणे पठितमस्ति प्रथमः भ्वादिगणः यः अस्ति तस्मिन् गणे कश्चन धातुः अस्ति कः धातुः इति चेत् दंशदशने इति धातुः अस्ति तस्य दंश संज स्वंजा स्वजां स्वंजां शपि इति सूत्रेण उपधा नकारस्य नाम अनुस्वारस्य लोपे दशति इति रूपं भवति उपधा भवति उपधा नाम अलोन्त्यात् पूर्व उपधा इत्यादिकमस्ति चिन्ता करणीया नास्ति तत्र अनुस्वारस्य लोपः भवति लोपः भवति चेत् दशति इति रूपम् इति वयं स्वीकुर्मः अतः उपसर्गस्य लोपः जातः यद्यपि दंशदशने इति धातुः दंश इत्यत्र अनुस्वारः आसीत् तस्य लोपः जातः तदनन्तरमपि दशति इति रूपं सिद्धम् इति एकः अंशः द्वितीयः अंशः अस्ति न अन्यः धातुः दशि दशने इति दशमगणे अपि पाठः कृतः अस्ति दंशदशने इति प्रथमगणे स्थितः धातुः तथैव दशि दशने दशि दंशने इति दशमगणे पठितः धातुः अपि अस्ति स च धातुः अस्ति चेत् सः आकुस्मीयः अत्र एकः शब्दः प्रयुक्तः अस्ति सः आकुस्मीयः वैयाकरणाः जानन्ति एव तान् प्रति वक्तव्यं नास्ति मया अन्यान् उद्दिश्य केवलं वदामि तत्र चुरादिगणे कुस्म इति कश्चन धातुः अस्ति तावत्पर्यन्तं ये धातवः पठिताः सन्ति ते सर्वेपि धातवः आकुस्मीयाः धातवः इति कथ्यन्ते अतः एषः दशि दंशने इति धातुः आकुस्मीयः अस्ति किं तेन आकुस्मीयत्वात् आत्मनेपदित्वं दंशयते इति रूपं लट्लकारे दंशयते इति रूपम् आकुस्मीयम् आत्मनेपदं निचः योगे एव निचः विकल्पात्
निजरहितस्य रूपस्य सिद्धिः भवति। यद्यपि निज विहितमस्ति किन्तु निजदस्ति विकल्पेन विहितमस्ति, अतः निज न भवति चेत् निजरहितं रूपमपि भवति। धातोः इदित्वात् नुम् भवति, तस्मात् दंशति इति रूपमपि सिद्धं भवति। एतद्विषये कौमुदी पंक्तिः, सिद्धांत कौमुद्याम् एषा पंक्तिः अस्ति। आकुस्मीयम् आत्मनेपदं निच संनियोगेन एव इति व्याख्यातारः। इदित्वात् निज अभावे दंशति इति रूपम्। नलोपे संजि साहचर्यात् श्वादेरेव ग्रहणम् इति तत्र उक्तमस्ति। एवं च दंशदशने इत्यस्य दशति इति रूपम्, दशिदंशने इत्यस्य निजभावे इदित्वात् नुमि दंशति इति रूपम्। अतः दशति दंशति इति उभयोः अपि सिद्धिः। धातुभेदस्तु अस्ति, अर्थभेदः नास्ति। अतः वयं मशकः दशति इति वदामः चेदपि शुद्धं वाक्यं, मशकः दंशति इति वदामः चेदपि शुद्धमेव वाक्यम्। अतः महती चिंता करणीया नास्ति। अग्रिमं वाक्यं मशकसम्बद्धमेव वाक्यम् अस्ति। अहो मशकानां दंशनं दशनं सोढुं न शक्यम्। दंशनं दशनम्, अत्रापि दंशनं दशनं चेति उभयमपि साधु एव। दंशदशने इति धातुपाठे दशने इति निर्देशात् नकारलोपे दशनम् इति रूपम्। दंशेः करणे ल्युटि नलोपो वाच्यः इति नलोपः इति धातुकाव्यव्याख्याने दृश्यते। दशि धातोः इदित्वात् नुमि दंशनम् इत्यपि रूपम्। पूर्वं दशति दंशति इत्यत्र यदुक्तमस्ति तदेव अत्रापि उच्यते इत्यपि रूपम्। दंशधातोः लटि इव करणार्थके ल्युटि रूपद्वयस्यापि सिद्धिः धातुभेदात्। अतः मशकानां दंशनम् इति उच्यताम् अथवा मशकानां दशनम् इति वा उच्यताम्, द्वयमपि साधु एव। अग्रिमं पृष्ठम् अस्ति। पाचकः पाकाय अग्निं प्रज्वालयति। अग्निं प्रज्वालयति। प्रज्वालयति इति रूपं न असाधु। असाधु स्यात् इति कथं भ्रमः उत्पन्नः भवति इति मया आदौ वक्तव्यम्। ज्वलति इत्यस्ति, निजन्ते ज्वलयति इति रूपं भवेत् खलु। ज्वलति ज्वलयति, ज्वालयति एवमेव प्रज्वालयति, प्रज्वलति। अग्निः स्वयं प्रज्वलति, अन्यः प्रज्वालयति। दीर्घः कथम् आगतः इति प्रश्नः। प्रज्वालयति इति रूपं न असाधु, साधु भवितुम् अर्हति। ज्वलधातोः ज्वल ह्वल ह्मल नमामनुपसर्गाद्वा इति गणसूत्रेण विकल्पेन मित्वात् अनुपसर्गे रूपद्वयं भवति। उपसर्गः नास्ति चेत् रूपद्वयं भवति। ज्वलयति ज्वालयति च इति। ज्वलयति इत्येकं रूपं, ज्वालयति इति अन्यत् रूपम्। उपसर्गे तो नित्यं मित्वं
मितां ह्रस्वः इति सूत्रेण ह्रस्वः, प्रज्वलयति इति रूपम्। अतः ज्वलति प्रज्वलति प्रज्वलयति इत्येव वक्तव्यं खलु। प्रज्वालयति इति रूपं न सिद्ध्यति अत्र। प्रज्वालयति इति रूपं तु लोके दृश्यते, किन्तु लोके बहवः दीपं प्रज्वालयतु इति रूपस्य प्रयोगं कुर्वन्ति एव। अतः कौमुद्याम् एवम् उच्यते। कथं तर्हि प्रज्वालयति इति? घञन्तात् तत्करोति तदा चष्टे इति सूत्रेण नौ इति एतस्य अयम् अर्थः। प्रज्वलनं नाम प्रज्वालः, भावे घञ् प्रत्ययः। प्रज्वलनं करोति इत्यर्थे तत्करोति तदा चष्टे इति सूत्रेण निच् विधीयते। प्रज्वालि इति निजन्तं रूपं, प्रज्वालि इति रूपं सिद्धम् अभवत्। अत्र मित्वप्रयुक्त ह्रस्वत्वस्य न प्रसक्तिः। ततः शबादिषु कृतेषु प्रज्वालयति इति रूपमपि सिद्धं भवति। सिद्धान्तकौमुद्यामेव एवं समर्थितम् इत्यतः प्रज्वालयति इत्यस्य प्रयोगः अपि न दोषाय इति सिद्धम्। अतः व्याकरणस्य बहुचिन्तनम् अकुर्वन्तः अस्मादृशाः निस्सङ्कोचं प्रज्वालयति इत्येतस्य रूपस्य प्रयोगं कर्तुं शक्नुमः एव। अग्रिमं वाक्यम् अस्ति। सः सर्वदा विना कारणं मां तर्जयति। तर्जयति इति वक्तव्यम् उत तर्जयते इति वक्तव्यम् इति प्रश्नः। तर्जयति इति प्रयोगः न असाधुः। तर्जयति इत्यपि प्रयोक्तुं शक्यते इत्युक्तम् अभवत्। तर्ज धातुः आत्मनेपदी, वस्तुतः तर्ज धातुः आत्मनेपदी अस्ति। अतः तर्जयते इति रूपं लट्लकारे। तर्जयन्निव केतुभिः इत्यादि प्रयोग दर्शनात् कुत्रापि काव्ये एवं प्रयोगः अस्ति। अतः कौमुद्याः तत्त्वबोधिनी टीकायां माधवीय धातुवृत्तौ च एवमुच्यते। निजन्तात् अस्मात् भौवादिकात् तर्जतेः वा हेतुमण्णिचि बोध्यः इति। तन्नाम परिवेशयति प्रभृतिषु यथा उक्तं। वयं पूर्वतनकक्षायाम् एतद् साधितवन्तः। परिवेवेष्टि इति वक्तव्यमासीत्, किन्तु परिवेशयति इति वदामः। तस्यापि साधुत्वं साधयितुं शक्यते, सर्वं वयम् उक्तवन्तः। तद्वदेव अत्रापि परिवेशयति प्रभृतिषु यथा उक्तं तथा निवृत्तप्रेषणाद् धातोः प्राकृते अर्थे निज् इष्यते इत्येतत् वचनम् अवलम्ब्य स्वार्थे निच् करणीयः। तत्रापि स्वार्थे निच् कृत्वा परिवेशयति इति साधु इति वयम् उक्तवन्तः। तद्वदेव अत्रापि स्वार्थे निच् करणीयम्। अवलम्ब्य अत्र स्वार्थे निच् करणीयः। तस्मात् तर्जयति इत्यपि सिद्धम्। नाम तर्जयति इति यदस्ति तत्र स्वार्थे निच् अस्ति इति वक्तव्यम्। एवमेव भर्त्सयति इत्यपि सः एव अर्थः। तर्जयति भर्त्सयति। कृदन्तरूपमालायाम् उच्यते। क्षीरस्वामी तु लक्ष्ये
वर्त्सयति इति दृश्यते इति आह। तेन अस्य धातोः परस्मैपदमपि भवति इति ज्ञेयं। तर्जयते इत्यपि तर्जयति इत्यपि ज्ञेयम्। तस्मात् वर्त्सयति इति रूपं साधितं भवति। वर्त्सयते इति आत्मनेपदित्वेन प्रयोगः तु अस्ति एव। अतः आत्मनेपदित्वेन वा प्रयोगः क्रियताम्, परस्मैपदित्वेन वा प्रयोगः क्रियताम्। सः मां तर्जयति इत्यपि भवितुमर्हति, तर्जयते इत्यपि भवितुमर्हति। अग्रिमं पृष्ठम् 48-शततमं पृष्ठम्। प्रथमं वाक्यमस्ति, मित्रा पुनर्मिलामः, आपृच्छामि भवन्तं। वयं पुनर्मिलामः, अहमिदानीं गच्छामि, तस्मिन् समये सः वाक्यप्रयोगं कुर्वन् अस्ति। भवन्तम् अहम् आपृच्छामि। आपृच्छामि इति अपशब्दः। आपृच्छे इति प्रयोक्तव्यम्। इत्युक्ते आत्मनेपदित्वेन प्रयोगः करणीयः। प्रच्च धातुः आङ् उपसर्गस्य योगे आत्मनेपदित्वं प्राप्नोति। आङि नु प्रच्छयोः इति वार्तिकम्। यदि आङ् उपसर्गः नास्ति तर्हि पृच्छति, पृच्छामि इत्येव रूपाणि। आङ् उपसर्गः अस्ति चेत् आपृच्छते, अहम् आपृच्छे इत्येव वक्तव्यम्। तस्मात् लटि प्रथमपुरुष एकवचने आपृच्छते इति रूपम्। अस्मिन् वाक्ये तु उत्तमपुरुष एकवचन रूपस्य प्रयोगः अस्ति। अतः अहं भवन्तम् आपृच्छे इति प्रयोगः करणीयः। प्राचीन प्रयोगः यथा आपृच्छस्व प्रियसखममुम्। मेघसन्देशे कालिदासस्य प्रयोगः एव अस्ति। अहं भवतः सखा अस्मि, आपृच्छस्व प्रियसखम् अमुम् इति प्रयोगः अस्ति। आपृच्छस्व इति प्रयोगः अस्ति। एवमेव यावन्मातरमापृच्छे इति रामायणे कुत्रापि प्रयोगः अस्ति। अतः स्मरणीयं सर्वदापि आपृच्छति इति न वक्तव्यम्, आपृच्छते, अहम् आपृच्छे इति वक्तव्यम्। तत्सम्बद्धः एव अन्यः प्रयोगः। अद्य मम गुरोः आपृच्छन समारम्भः अस्ति। गुरुः यः विद्यालये पाठयन् आसीत् सः सेवानिवृत्तः भविष्यति। श्वः आरभ्य सः विद्यालयं नागमिष्यति। अद्य कश्चन कार्यक्रमः क्रियते तदर्थं। कः कार्यक्रमः इति चेत् आपृच्छन समारम्भः। आपृच्छनम् इति अपशब्दः। आपृच्छनम् इति प्रयोक्तव्यम्। आपृच्छनं न आप्रच्छनम्। धातुः प्रच्छ, प्रच्छ ञीप्सायाम् इति धातुः अस्ति। धातुः प्रच्छ इति, न तु पृच्छ इति। ल्युटि संप्रसारणस्य न कोऽपि अवकाशः। संप्रसारणं भवति चेत् धातुः प्रच्छ अस्ति चेदपि पृच्छ इति रूपाणि भवन्ति। यथा लट्लकारे पृच्छति इति भवति, तथा रूपाणि सम्भवन्ति। धातुः प्रच्छ इति, न तु पृच्छ इति। लुटि संप्रसारणस्य न कोऽपि अवकाशः। संप्रसारणे सति एव रेफस्य ऋकारः प्र इत्यस्य स्थाने पृ इति।
लटितो संप्रसारणम् अस्ति, अतः पृच्छति इति रूपम्। लट् लकारे तु पृच्छति, किन्तु प्रच्छनम् इत्येव भवति। पृच्छति इत्येव आङ् उपसर्गः अस्ति चेत् पुनः आपृच्छते इत्येव। अनन्तरं तु इदानीं यद् वक्तुम् इष्टमस्ति आप्रच्छनं लुट् प्रत्ययान्तं रूपम्, अत्र तु आप्रच्छनम्, अतः कार्यक्रमः अस्ति आप्रच्छनसमारम्भः इत्येव वक्तव्यं भवति। अग्रिमं वाक्यम्, एतां गोष्ठीम् अध्यक्षवर्यः स्वीकरोति। भवन्तः जानन्ति अस्माकं कार्यकर्तॄणाम् अनेकाः गोष्ठ्यः प्रवर्तमानाः एव भवन्ति। गोष्ठीं कः स्वीकरोति इति प्रश्नः। तदा कश्चन उत्तरं वदति, एतां गोष्ठीम् अस्माकम् अध्यक्षवर्यः एव स्वीकरोति इति। गोष्ठीं निर्वहति इति प्रयोगः उचितः स्यात्। गोष्ठीं स्वीकरोति इति न वक्तव्यं, गोष्ठीं निर्वहति इति प्रयोगः उचितः स्यात्। स्वीकरणं नाम आदानम्, एवं स्वीकरणम् आदानम् अस्ति। प्रकृतवाक्ये आदानं न अपेक्ष्यते। आदानेन न कोऽपि अर्थः अत्र। गोष्ठी तु निरुह्यते, गोष्ठ्याः सञ्चालनं क्रियते, निर्वहणं क्रियते। गोष्ठी तु निरुह्यते, न तु स्वीक्रियते। अतः गोष्ठीं निर्वहति इति प्रयोगः एव औचित्यम् आवहति। प्रादेशिकभाषायां निर्वहणार्थे स्वीकारस्य प्रयोगः दृश्यते। विभिन्नासु मातृभाषासु एषः महोदयः गोष्ठीं स्वीकरोति इति प्रयोगः क्रियते। तस्मिन् अर्थे यत् क्रियापदमस्ति तद् मातृभाषायां प्रयुज्यते। तेन संस्कारेण वयमपि गोष्ठीं स्वीकरोति इति वदामः। किन्तु तथा कथनं न तथा उचितं। गोष्ठीं निर्वहति इति कथनमेव समीचीनम्। तदनुकुर्वन्तः एतादृशानि वाक्यानि प्रयुञ्जते केचन। अस्माभिः तस्य परिहारः करणीयः। अग्रिमं वाक्यमस्ति, सः प्रथमं स्थानं प्राप्तुं बहुधा प्रयतितवान्। प्रयतितवान् इति असाधु, प्रयत्तवान् इति वक्तव्यं। बहूनां संभाषणे लेखनेपि एषः प्रयोगः दृश्यते, प्रयतितवान् इति। प्रयतितवान् इति असाधु, प्रयत्तवान् इति प्रयोक्तव्यं। प्रयत्नार्थकः यति धातुः ईदित्, यति तत्र ई अस्ति, ईदित् अस्ति। तस्य निष्ठासंज्ञके क्तवतु प्रत्यये परे, क्तप्रत्ययः क्तवतु प्रत्ययः, तयोः द्वयोः प्रत्यययोः निष्ठा इति संज्ञा अस्ति। अतः निष्ठासंज्ञके क्तवतु प्रत्यये परे श्वीदितो निष्ठायाम् इति सूत्रेण इण् निषेधः। अतः प्रयत्तवान् इत्येव रूपम्। प्रयतितवान् इति न भवति, प्रयत्तवान् इति वक्तव्यम्। किन्तु यदि आग्रहः, यद्याग्रहः प्रयतितवान् इति विषये, तर्हि यति धातोः निचि क्तवतुवति रूपमिदं स्वीक्रियताम्।
प्रयतितवान् इत्येव साधु इति अहं साधयितुम् इच्छामि इति वदामि चेत् तत्रापि ग्रन्थकारः मार्गं दर्शयति। सः एव धातुः किन्तु निजन्तं रूपमस्ति, तदनन्तरं क्तवतु प्रत्ययः तथा उच्यते चेत् तदा साधयितुं शक्यते। निवृत्तप्रेषणात् धातोः इति पूर्वं यदुक्तमस्ति तद्वदेव अत्रापि वयं तस्मिन् अर्थे पुनः णिच् इति उक्त्वा, स्वार्थे णिच् इति उक्त्वा साधयितुम् इच्छामः चेत् साधयितुं मार्गमपि दर्शयति ग्रन्थकारः। तस्य आशयः प्रयतितवान् इति प्रयोगस्य अपेक्षया प्रयत्तवान् इति प्रयोगः एव प्रशस्ततरः इति। एतावता अद्यतनं पाठं समापयामि। नमो नमः।